हरि ओम तत्सत्। ओम गुरु ब्रह्मा गुरु विष्णु गुरुदेवो महेश्वरः साक्षात् परब्रह्म तस्मै श्री गुरवे नमः। शुक्लं शशिवर्णं चतुर्भुजं ध्याये सर्वविघ्नं प्रशान्तये शान्ताकारं भुजगशयनं पद्मनाभं सुरेशं वन्दे विष्णुं हरहरः सर्वलोकैकनाथं ब्रह्मानन्दं परमसुखदं केवलं ज्ञानमूर्तिं द्वन्द्वातीतं सद्गुरुं नमामि। एकनित्यविमलमचं सर्वाधिसाधिभूतं भावातीतत्रिगुणरहितं सद्गुरुं नमामि। ब्रह्मनिवाय ब्रह्महितजहित कृष्णाय गोविन्दाय नमो नमः। तुमेव माता च पिता तुमेव तुमेव बन्धुः सखा तुमेव विद्या तुमेव तुमेव सर्वं मम देव देव तुमेव सर्वं। हरि बोला। ओम नमो भगवते वासुदेवाय। ଜରି ନଡ଼ିଆ ପକ, ଯିଏ ଯାହା ପକାଇବା କଥା ପକ। 10 ଟଙ୍କା, 5 ଟଙ୍କା, 15 ଟଙ୍କା, 20 ଟଙ୍କା। ଯଜ୍ଞ ପୁରୁଷ ନାରାୟଣ।